सहस्रेण दृढेन चित्वा तत पदं परिमार्गित्वयं यस्मिन् गताः निवर्तन्ते भूय त्वमेव चाद्यं पुरुषं प्रपद्ये यत प्रवृत्ति प्रसुता पुराणे निर्माणमोह चित्तशङ्खदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वे विमुक्ता सुखदुःखसन्ने गच्छन्त्यमूढा पदमाव्ययं तत् न तद्दास्यते सूर्यो न शशाङ्को न पावकः यद्रत्वा न निवर्तन्ते तद्धामा परमं मम ममेवांशो जीवलोके जीवभूतः सनातनः मनःष्ठा इन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामति स्वरं गृहीत्वैतानि संयाति वायुर्ग्रन्थानि वाशयात् श्रोत्रं चक्षुर्कर्षणं च रसनं घ्राणमेव च अतिष्ठाय मनसाय विषयानोपसेवते उत्क्रामन्तं स्थितं वापि भुजानं वा गुणान्वितं पश्यन्ति ज्ञानचक्षुष यतन्तो योगिनश्वेनं पश्यन्तात्मानवर्षितं यतन्तो योक्तुतात्मानो नैनं पश्यन्त चेतसः यदादित्यं गतं तेजो जगत्पाशयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धिमामकं गामाविश्य भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकम् अहं वैश्वानरो भूत्वा प्राणिना देहमार्षितं प्राणापानसमायुक्तं पञ्चामनं चतुर्विधं सर्वशचाहं हृदिसन्निविष्टो मतस्मृतिज्ञानमुपोहनं च वेदे स्वसर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वामिमो पुरुषो लोके रक्षाचरेव च स सर्वाणि भूतानि कूटच्छोचर उच्यते उत्तमः पुरुषवस्त्रण्यं परमात्मेनुदारत यो लोकत्रयमाविश्य दीपज्योचर उच्यते यस्माक्षरम् अतीतोऽहं मत्सरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतिभा पुरुषोत्तम यो मामेवं सम्मूढो जानाति पुरुषोत्तम स सर्वभजति मा सर्वभावेन भारत इति गृहममं शास्त्र विधिमुक्तमयामकं स सर्वभूतिमान् शाकूटच्छोचर भारत ॐ तत्सविति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णाय अर्जुनसंवादे पुरुषोत्तम योग नाम पंचदशोऽध्याय श्रीकृष्णाय प्रणमस्तु। વાહ નથી લાગતું કે સરવૈયાની સડતી હોય હે કુળદેવી માળી સડતી રાખો અમારા કુળની આવું આપણે ગાઈએ છીએ. હા, અને માને મેં પરણાવી. ધન્યવાદ. આવા જનેતા